ध्यामि सज्जो जाताय वै नमो नमः भवे भवे नमः तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् विघ्नेश्वराय नमः गोक्षीरं समर्पयामि ॐ तद्विक्रावरुणाकारुषं विष्णोरस्वस्य वाजिनः सुरभिरोमुखागतृणगम्मायुगं सितारिषतो दद्नास्नापयामि तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् दद्नास्नापयामि ॐ शुक्रमसि ज्योतिरजि देवावसवितात् प्रणादच्छिद्रेण पवित्रेण वसा सूर्यस्य रश्मिभिः आज्येन स्नापयामि तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ मधुवातारताय देमधुक्षरन्ति सिन्धवः माध्वेरण सन्तोषधेः मधुनक्तमधोसतिमदेवार्तिभगं व्रजः मधोज्जौरस्नापिता मधुमान्न वनस्पतिर्मधुभागुमस्तु सूर्यः माद्वीर्गावो भवन्तु नः मधुना स्नापयामि तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् गं गणपतये नमः मधुना स्नापयामि ॐ स्वादः पवस्य दिव्याय जन्मने स्वादरिन्द्राय सहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतितमागो अथाभ्यः शर्करया स्नापयामि शर्करया स्नापयामि या फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूदास्थानामञ्चन्त्वगुंहसः विघ्नेश्वराय नमः एकदन्ताय विद्महे वक्रतुण्डाय एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैः बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तानन्दं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतं आविर्भूतं च सुष्ठाध्यो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः विभाशक्ति पञ्चामृतस्नानं समर्पयामि आपोहितांशो भवः स्थानभोज्येतधातनां हेरणाय चक्षते यावस्यवतमूर्तः तस्याभाजीजनः उषतीवमातरः तस्मारङ्गवामवः क्षयाय जन्मधः आपो जनयधाचनः शुद्धोदकस्नानमहं समर्पयामि ब्रह्मासि तं साक्षादात्मा मां पाहि पाहि समन्ताध्यामि सज्जो जाताय वै नमो नमः तत्पुरुषाय विद्महे वक्र एकदन्तं चतुर्हस्तं पाशमङ्कुशं